अभिवादनं भो प्रियमित्राणि। आकाशवाणीतः प्रसार्यमाणया संस्कृतसाप्ताहिकी इत्याख्यया संस्कृतस्य साप्ताहिकपत्रिकया सह वयं स्मः उपस्थिताः। अहमस्मि कार्यक्रमस्य उद्घोषकः कृष्णप्रसादोपाध्यायः। आशास्ति यत् भवन्तः सर्वे सुखिनः सन्ति, पूर्ववच्च अस्मान् स्वप्रेम्णा अनुग्रहीष्यन्तीति निवेदनमपि। आदरणीयाः प्रियाः श्रोतारः, अस्मिन् साप्ताहिक संस्करणे अस्मदीया कनिष्ठा भगिनी साधना शर्मा महोदया समुपस्थितास्ति सुभाषितेन सह। आयान्तु रसास्वादनं कुर्वन्तु भवन्तः मनोहरस्य अस्य सुभाषितस्य। उपदेशो न दातव्यो यादृशे तादृशे नरे, पश्य वानरमूर्खेण सुगृही निगृही कृता। हमें हर किसी को सलाह नहीं देनी चाहिए, खासकर उन लोगों को जो मूर्ख हैं या सलाह सुनने की स्थिति में नहीं हैं। मूर्ख व्यक्ति उपदेश को समझ नहीं पाता और नुकसान पहुंचा सकता है, जैसा कि कहानी में एक पक्षी के साथ हुआ था, जिसने एक वानर को घर बनाने की सलाह दी और बदले में वानर ने उसका घोंसला तोड़ दिया। यह श्लोक सिखाता है कि उपदेश हमेशा योग्य व्यक्ति को ही देना चाहिए। कर्णप्रियाय सुभाषिताय साधुवादाः डॉक्टर साधना शर्मणे। दयालवः श्रोतारः, कथं सुन्दररीत्या अस्माकं मार्गदर्शनं कृतम् अनेन सुभाषितेन। संस्कृतसाहित्यं ज्ञानविज्ञानपूर्णं नैतिकविमर्शयुतं च अस्ति। अस्मिन्नेव ज्ञानसागरे स्तोत्रसुभाषितादयः मणयः अपि प्रवहन्ति। मित्राणि, श्रीमद्भगवद्गीतायाः माहात्म्यम् आदाय कतिपयैः सुप्रसिद्धैः श्लोकैः सह उपस्थिता अस्ति सुमधुरस्वरस्य स्वामिनी रिंकू जोशीवर्या। प्रसंगाख्येऽस्मिन् प्रभागे आगच्छन्तु, शृण्वन्तु च। गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान्, विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने, सकृद्गीताम्भसि स्नानं संसारमलनाशनम्। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः, या स्वयं पद्मनाभस्य मुखपद्माद्विनिः श्रुता। भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिः श्रुतम्। गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः, पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र गीता, मेको देवो देवकी पुत्र एव। एको मन्त्रस्तस्य नामानि यानि, कर्माप्येकं तस्य देवस्य सेवा। मित्राणि, भवन्तः सर्वेपि अस्य मनोरञ्जकाय प्रसारणाय कृतज्ञतां प्रकटयितुम् अस्माभिः सह सम्मिलिताः भवन्तु। साधुवादाश्च वितरन्तु रिंकुवर्यायै। अयि संस्कृतरसलोलुपाः सरसिकाः श्रोतारः, अस्मिन् क्रमे अग्रे गच्छन् अहं सर्वान् उत्तमश्रोतृवृन्दान् कार्यक्रमस्य ज्ञानविज्ञानविभागं प्रति नयामि, यत्र पुनीतत्रिपाठिवर्यः लब्धप्रतिष्ठितस्य विदुषः साक्षात्काराय उपस्थितोऽस्ति। नमो नमः श्रोतारः। संस्कृतसाप्ताहिक्याः ज्ञानविज्ञानप्रभागेऽस्मिन् अद्य अस्माभिः सह संवादाय समुपस्थिताः वर्तन्ते प्रोफेसर धर्मदत्त चतुर्वेदी महोदयाः। महोदयः, स्वागतं करोमि अहं पुनीतत्रिपाठी भवताम् आकाशवाणीपक्षतः। महोदयः, सर्वादौ प्रष्टुमिच्छामि यत् भवतां संस्कृते रुचिः कथम् अभवत्?
एवमस्ति मम कुले मम पितामह पंडित स्वामी प्रसाद चौबे ग्राम पत्रालयस्य नाम आरी जनपदा महोबा उत्तर प्रदेश संस्कृतज्ञः आसीत् संस्कृत कर्मकाण्डम् अपि सः कारयति अस्ति तस्यैव ज्येष्ठपुत्रः आचार्य यमुनाप्रसाद शास्त्री प्राचार्य श्री रामकृष्ण संस्कृत महाविद्यालय मौरानीपुरे झांसी जनपदे आसीत् पितामहेन अहं तत्र समर्पिता पितामह मम ज्येष्ठ पितृव्याय तत् अयं संस्कृतं पाठनीयः तर्हि मम प्रवेशः प्रथमा कक्षायां तत्र चतुस्सप्त्युत्तर 19 ख्रीष्टाब्दे तत्र श्री रामकृष्ण संस्कृत महाविद्यालये प्रवेशः अभवत् तर्हि प्रथमा कक्षातः स्वज्येष्ठ पितृव्यनिर्देशने अहं तत्र उत्तरमध्यमापर्यन्तं शिक्षां प्राप्तवान् पितृव्यस्य आचार्य यमुनाप्रसाद शास्त्रिणः प्राचार्यस्य अतीव सम्यक् तत्र अनुशासनम् आसीत् 70 छात्राः तत्र छात्रावासे निवसन्ति स्म अतीव सम्यक् रूपेण संस्कृताध्ययनं चतुर्वादने ते सर्वान् छात्रान् शङ्खं वादयित्वा उत्थापयन्ति स्म सर्वे छात्राः लोक सिद्धांत कौमुद्या तर्क संग्रहस्य ज्योतिष प्रबोधस्य तावत् तत्र आवृत्तिं कुर्वन्ति स्म ते पाठयन्ति स्म प्रश्नान् कुर्वन्ति स्म येन संस्कृत ज्ञानं मम तावत् सम्यक् रूपेण सञ्जातम् एवं च मञ्चेषु मम कृते तत्र केचन अवसराः प्राप्ताः येन मया भाषणानि कृतानि पुरस्काराः लब्धाः तेन मम संस्कृते अत्यन्तं रुचिः सम्पन्ना। अस्तु आचार्यः, सामान्य जनानां संस्कृत भाषां प्रति आकर्षणं केन प्रकारेण जनयितुं शक्यते, कृपया प्रतिपादयन्तु। यथा जानाति सांप्रतिकं परिवेशं विज्ञान चिकित्सा उद्योग वाणिज्य विधि विषयाणाम् अधिकाधिकं वातावरणं दृश्यते। वृत्ति प्रधानम् एतत् जगत्, अर्थ प्रधानं जगत्। अर्थ प्रधाने जगति सर्वे तामेव शिक्षां गृह्णन्ति यया शिक्षया अधिकं धनं लभ्यते। तदपि सत्यं, धनस्य आवश्यकता अस्ति, यतोहि धनात् धर्मः तथा सुखम् इति अन्यत्। तथापि अद्य बहु व्ययः भवति गृहस्थ परिवारस्य परिपोषणाय शिक्षादानाय बालकानां कृते धनस्य आवश्यकता भवति। संस्कृत भाषा अमृत ज्ञान प्रदायिनी शिक्षा वर्तते, मोक्ष प्रदायिनी शिक्षा वर्तते, जीवन सुचिता विधायिका संस्कृत शिक्षा वर्तते, आत्मतत्व ज्ञान प्रदायिका संस्कृत शिक्षा वर्तते, आध्यात्मिकी शिक्षा संस्कृत शिक्षा वर्तते। आध्यात्मिकीं शिक्षां त्यक्त्वा छात्राः अद्य MBBS तत्र अभियन्ता इंजीनियर इत्यादि पदे गन्तुमिच्छन्ति। तेषां विद्यालये छात्राणां बाहुल्यमस्ति। अस्माकं परम्परागत संस्कृत शिक्षालये विश्वविद्यालयेषु तथा छात्राणां प्रवेशः नास्ति, अर्थात् अल्पीयांशाः एव छात्राः अत्र आगच्छन्ति। येन कारणेन अत्र तावत् संस्कृतज्ञाः अधिकरूपेण संस्कृत छात्राः नायान्ति। तथापि अस्माकं कर्तव्यमस्ति यत् तेषां कृते वेदोपनिषत् गीता रामायण धर्मशास्त्रादि ज्ञानम् अस्माभिः कारयितव्यम्। येन ते मानव जीवनस्य उद्देश्यं मानवतां सदाचारं त्यागं परोपकारं च ते जानन्तु। एतद्धिया संस्कृत शास्त्राणां प्रचारः आवश्यकः अस्ति। प्रचारेणैव संस्कृते सामान्यजनानां प्रचारेणैव संस्कृताध्ययने सामान्यजनानां प्रवृत्ति भविष्यति। ग्रामं ग्रामं गत्वा अस्माभिः संस्कृत भाषायाः तत्शास्त्राणाम् उपदेशः दातव्यः। तदा एव तावत् अधिकाधिकाः जनाः ये भौतिकवादिनः जनाः सन्ति ते अध्यात्म प्रवृत्तिकाः भवन्तु। एतद्धिया तत्र एतेषां शास्त्राणाम् उपदेशः प्रचारः प्रसारस्य प्रत्येकं संस्कृतज्ञैः कर्तव्यः। सत्यमुक्तं भवता। अधुना अहम् अन्तिमं प्रश्नं प्रष्टुमिच्छामि यत् भवन्तः कवयः काव्यरस पातुं कथम् उत्सहन्ते श्रोतारः। साधु मया अल्पेन कालेन वक्तव्यं। ते धर्मं न जानन्ति, कर्तव्यं न जानन्ति,
मातु पितुश्च सेवां न कुर्वन्ति अभियन्तारः सन्ति तेषां कृते एकं काव्यमस्ति। कथं पिबति नो युवजन वृन्दम्, अरे कथं पिबति नो युवजन वृन्दम्, भक्तिरसां भागवतीं ताम्, भक्तिरसां भागवतीं ताम्। अद्य चित्रपट नग्न गीतिकां गायति युवजन वृन्दम्, दूरदर्शने नृत्यति कस्मात् अल्पवसन नारी वृन्दम्। नाकर्णयते रासगीतिकां, नाकर्णयते रासगीतिकां, भक्तिरसामृत दिव्य कथां। कथं पिबति नो युवजन वृन्दम्, भक्तिरसां भागवतीं ताम्। वित्ताहरणं सततं ध्यायति, ध्यायति नो मुनिजन वचनम्, वाचैते भागवती वक्ता, वाचैते भागवती वक्ता। कथं कथां वञ्चयते ताम्, कथं पिबति नो युवजन वृन्दम्, भक्तिरसां भागवतीं ताम्। पुरा सत्यमर्यादा व्रतिनः, कथावाचिका केचित् छलिनः, कोटिधनार्जन मतयो वणिजो, दधते सत्य कथां नो ताम्। कथं पिबति नो युवजन वृन्दम्, भक्तिरसां भागवतीं ताम्। सम्प्रति कलौ मानसं विकृतं, सम्प्रति कलौ मानसं विकृतं, भेद बुद्धयो जायन्ते, और राजधनाहरणं कुर्वाणा छद्मवेषिणो जायन्ते। नैव शक्यते, नैव शक्यते वक्तुं किंचित, दहतात् कोऽपि कुनीतिं ताम्। कथं पिबति नो युवजन वृन्दम्, भक्तिरसां भागवतीं ताम्। महोदयः, भवते प्रकल्पिताय निज बहुमूल्य समयाय बहुशः धन्यवादाः। नमो नमः। सुधयः श्रोतारः, एतादृशं व्यक्तित्वं चरित्रं च अस्माकं संस्कृतक्षेत्रे अग्रे गन्तुमुत्सुकानां यूनां मार्गदर्शनम् अवश्यं करिष्यति। तथा च साक्षात्कारकर्त्रे प्रदात्रे च साधुवादान् समर्पयन्तः सम्प्रति वयम् अग्रे सरामः संस्कृत दिग्दर्शन विभागं प्रति। यत्र गणेश हेगड़े वर्यः अस्मान् सूचयति किन्नु खलु प्रचलति संस्कृत जगति, के किंकिंच कुर्वन्ति कुर्वन्तश्च सन्ति संस्कृतस्य प्रचार प्रसाराय इति। जम्मूस्थ श्री कैलख ज्योतिष एवं वैदिक संस्थान ट्रस्ट द्वारा केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेड़ीवर्यः ऐषमः श्री कैलख संस्कृत पुरस्कारेण सम्मानितः। नवदिल्लीस्थ केन्द्रीय संस्कृत विश्वविद्यालये गतसप्ताहे भव्य पुस्तक प्रकाशन महोत्सवः आयोजितः। अस्मिन् कार्यक्रमे मुख्यातिथिः राष्ट्रिय स्वयंसेवक संघस्य सहकार्यवाहः दत्तात्रेय होसबाळेवर्यः 43 नूतन पुस्तकानां प्रकाशनं कृतवान्। कामेश्वरसिंह दरभंगा संस्कृत विश्वविद्यालयस्य स्नातकोत्तर दर्शन विभागस्य महर्षि सांदीपनी वेदविद्यापीठस्य च सहयोगे आयोजितस्य 3 दिवसीयस्य अखिल भारतीय वैदिक संगोष्ठ्याः आरम्भः गुरुवासरे अभवत्। संगोष्ठ्याः विषयः आसीत् वैदिक मन्त्राणां दार्शनिकं विश्लेषणम्। बेंगलुरुस्थे संस्कृतभारत्याः प्रधानकार्यालये अक्षरम् इत्यत्र डिसेम्बर् मासस्य आरम्भात् अद्यावधि यावत् गीताजयन्तीमुपलक्ष्य विविध सांस्कृतिक कार्यक्रमाः आयोजिताः आसन्। द ट्रिब्यून् पत्रिकायां प्रकाशितं वर्तते यत् 77 वर्षेभ्यः परं प्रथमवारं पाकिस्तानस्य विश्वविद्यालयेषु संस्कृतस्य अध्यापनं जातं। लाहोर प्रबन्ध विज्ञान विश्वविद्यालयेन नूतनः संस्कृत पाठ्यक्रमः प्रारब्धः। केन्द्रीय संस्कृत विश्वविद्यालये महता उत्साहेन सांस्कृतिक वैभवेन च भव्य भारतीय भाषा महोत्सवः आयोजितः। साधुवादाः श्री गणेशाय। स्नेहपूर्णाः श्रोतारः, वयं सर्वेपि जानीमः यत् बालाः अस्माकं जीविताः अमूल्यनिधयः भवन्ति। तेषां मार्गदर्शनाय बालमनोवल्लरी
इत्याख्ये अग्रिमे भागे अस्ति कोमलकण्ठिका सुषमा कुमारी वर्या। स्वागतमस्ति भगिन्याः सुषमायाः। बालमनोवल्लर्याः अङ्केऽस्मिन् अद्य वयं समयविषये जानीमः। अहं प्रातः उत्तिष्ठामि। नमो नमः। मम नाम सन्दीपः। अहं मम दिनचर्यां वदामि। नमो नमः। मम नाम खुशी। अहम् अपि मम दिनचर्यां वदामि। अहं प्रतिदिनं प्रातः 5 वादने उत्तिष्ठामि। प्रथमं भूमेः वन्दनं करोमि, मातापितरौ च नमामि। ततः उषः पानं करोमि, कवोषणं जलं पिबामि। अहं सपादं 5 वादने शौचं करोमि। तदनन्तरं मुखप्रक्षालनं, दन्तधावनं च करोमि। अहं 5:30 वादने सूर्यनमस्कारं, योगासनं च करोमि। अहं 6 वादने स्वाध्यायं करोमि। अहं 6:30 वादने मम परिसरं स्वच्छं करोमि। ततः पादोन 7 वादने स्नानं करोमि। अहं 7 वादने प्रार्थनां करोमि, गीतापाठं च करोमि। तदनन्तरं मातुः पितुः च चरणवन्दनं करोमि। अहं 7:30 वादने प्रातराशं करोमि। तत्पश्चात् 8 वादने विद्यालयं गच्छामि। उत्तमम्। सुषमायै साधुवादान् समर्प्य वयम् आशान्विताः भवामः यत् अस्माकं देशस्य भावि नागरिकेभ्यश्च उपर्युक्तः संवादात्मकः विषयः रोचकः भविष्यतीति। मित्राणि, अस्माकं देशः अनेकवर्णैः, भाषाभिः, वेशभूषाभिः, व्यञ्जनैश्च युक्तः समग्रः सजीवश्च इन्द्रधनुषः अस्ति। अस्य इन्द्रधनुषस्य कैश्चित् भाषिकवर्णैः सह एकं भारतं श्रेष्ठं भारतम् इत्युपक्रमे ऋचा झाः अस्माकं सम्मुखे अस्ति। सा श्रावयति कानिचन विभिन्नभाषाभाषितवाक्यानि। तत्र वैशिष्ट्येन मैथिल्यमपि भविष्यति। प्रथमं वाक्यं। भारतस्य संस्कृतिः अतीव प्राचीना समृद्धा च अस्ति। भारत की संस्कृति बहुत पुरानी और समृद्ध है। मैथिली में भारत की संस्कृति बड़ पुरान और समृद्ध छे। द्वितीयं वाक्यं। भारतीय जनाः उल्लासेन उत्सवान् आचरन्ति। भारतीय लोग त्योहारों को खुशी से मनाते हैं। मैथिली में भारत के लोग खुशी से पर्व त्योहार सब मनबै छे। तृतीयं वाक्यं। भारते सर्वे धर्माः आदरणीयाः सन्ति। अत्र सर्वे जनाः च मिलित्वा निवसन्ति। भारत में सभी धर्मों का आदर किया जाता है। यहाँ सभी लोग मिलजुल कर रहते हैं। मैथिली में भारत में सब धर्म को मान देल जाय छे, एते लोग मिलजुल कर रहे छे। चतुर्थं वाक्यम्। अत्र नृत्य संगीत कलानां सुंदर परंपरा अस्ति। यहाँ नृत्य संगीत और कला की सुंदर परंपरा है। मैथिली में एते नृत्य संगीत आ कला के बड़ नीक परंपरा छे। पंचमं वाक्यम्। अस्माकं संस्कृतौ प्रकृतिः अपि पूजनीया अस्ति। हमारी संस्कृति में प्रकृति पूजनीय है। मैथिली में अपन संस्कृति में प्रकृति का सेहो पूजल जाय छे। धन्यवाद। धन्यवाद भरितभावैः सह ऋचायै साधुवादाः समर्प्यन्ते। प्रियाः सुधयः श्रोतारः, कार्यक्रमस्य नूतनतायै भवतां मेलमाध्यमेन सम्प्रेषिताः प्रतिक्रियाः अस्मान् प्रेरयन्ति। एतदर्थं वयं कार्तक्यभावान् प्रकटयामः। भवन्तश्च कार्यक्रमसम्बद्धाः स्वीयप्रतिक्रियाः ईमेल माध्यमेन एव प्रेषयितुं प्रार्थयन्ति। अस्माकं ईमेल सङ्केतो वर्तते samskritasaptahiki@gmail.com इति। साम्प्रतं तु समागतास्ति अङ्कस्य अस्य विरामवेला। प्रयाणाय च सम्प्रति अनुज्ञापयन्तु भवन्तः। आगामि सप्ताहे नवमेकं रञ्जकम् अङ्कमादाय यथासमयं पुनर्मिलामः। तावत् पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्। भवतु तावत् शुभं मङ्गलञ्च।